नमस्ते प्रिय प्रेक्षक अत्र श्रीमदा व्यादव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ध्यानयोगमिति षष्ठतम अध्यायात् समुद्धृतः अष्टविंशतितमः श्लोकः अहमत्र पठामि। युज्यन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्शम् अत्यन्तं सुखमश्नुते। अथ श्लोकस्य पदच्छेदः युज्यन् एवं सदा आत्मानं योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्शम् अत्यन्तं सुखम् अश्नुते। अनन्तरम् अन्वयः एवं सदा आत्मानं युज्यन् योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्शम् अत्यन्तं सुखम् अश्नुते। अन्ते श्लोकस्य सारांशश्च इत्थं सदा स्वमनः आत्मानं दृढयन् योगी कल्मषरहितः सन् प्रयासं विना ब्रह्मानुभूतिं परमानन्दं प्राप्नोति इति श्लोकस्य सारांशः। धन्यवादः।